श्रीमते रामानुजाय नमः। श्रीस्तवः श्रीवत्सचिह्नमिश्रेभ्यो नम भुक्तिमधीमहे। यदुक्तयस्त्रयी कंठे यान्ति मंगलसूत्रताम्। स्वस्ति श्रीर्दिशतः दशेष जगतां सर्गोपसर्गस्थितिः। स्वर्गं दुर्गतिमापवर्गिकपदं सर्वं च कुर्वन् हरिः। यस्यावीक्ष्य मुखं तदिङ्गितपराधिनो विधत्तेऽखिलम्। क्रीडेयं खलु नान्यथास्य रसदा स्यादैकरस्यात्तया। हे श्रीर्देवि समस्तलोकजननीं त्वां स्तोतुमिहामहे। युक्तां भावय भारतीं प्रगुणय प्रेम प्रधानां धियम्। भक्तिं भन्दय नन्दयाश्रितमिमं दासं जनं तावकम्। लक्ष्यं लक्ष्मीकटाक्ष वीक्षि विसृतेस्ते स्यामचामी वयम्। स्तोत्रं नाम किमामनन्ति कवयो यद्यन्यदीयान् गुणान्। अन्यत्र त्वसतोधिरोप्य भणिति सातरी वन्ध्यात्वयि। सम्यक् सत्यगुणाभिवर्णनमथो ब्रूयुः कथं तादृशी। वाग्वाचस्पतिनापि शक्यरचना त्वत्सद्गुणान्नो निधौ। ये वाचां मनसां च दुर्ग्रहतया ख्याता गुणास्तावकाः। तानेव प्रतिसाम्बुजिह्वमुदिता हैमामिका भारती। हास्यं तत्तु न मन्महे न हि चकोरियेकाखिलां चन्द्रिकां। नालं पातुमिति प्रगृह्य रसनामासीत सत्यां तृषी। क्षोदीयानपि दुष्टबुद्धिरपि निस्नेहोऽप्यनीहोऽपि ते। कीर्तिं देवि लिहन्नहं न च बिभेम्यज्ञो न जिह्रेमि च। दुष्येत् सा तु न तावता न हि शुना लिढापि भागीरथी। दुष्येच्छ्वापि न लज्जते न च बिभेत्यार्तिस्तु शाम्येच्छुनः। ऐश्वर्यं महदेव वाल्पमथ वा दृश्येत पुंसां हियत्। तल्लक्ष्म्याः समुदीक्षणात्तवयतः सार्वत्रिकं वर्तते। तेनैतेन न विस्मये महि जगन्नाथोऽपि नारायणः। धन्यम् अन्यतैक्षणात्तवयतः स्वात्मानमात्मेश्वरः। ऐश्वर्यं महदेव वाल्पमथ वा दृश्येत पुंसां हियत्। तल्लक्ष्म्याः समुदीक्षणात्तवयतः सार्वत्रिकं वर्तते। तेनैतेन न विस्मये महि जगन्नाथोऽपि नारायणः। धन्यम् अन्यतैक्षणात्तवयतः स्वात्मानमात्मेश्वरः। ऐश्वर्यं यदशेषपुंसि यदिदं सौन्दर्यलावण्ययोः। रूपं यच्च हि मङ्गलं किमपि यल्लोके सदित्युच्यते। तत्सर्वं त्वदधीनमेव यदतः श्रीनित्यभेदेन वा यद्वा श्रीमदितीदृशेन वचसा देवि प्रथामश्नुते। देवि त्वन्महिमावधिर्न हरिणा नापि त्वया ज्ञायते। यद्यप्येवमथापि नैव युवयोः सर्वज्ञता हीयते। यन्नास्त्येव तदज्ञतामनुगुणां सर्वज्ञताया विदुः। व्योमाम्भोजमिदन्तया किलमिदं भ्रान्तोऽयमित्युच्यते। लोके वनस्पति बृहस्पति तारतम्यम् यस्याः प्रसादपरिणाममुदाहरन्ति। सा भारती भगवती तु यदीयदासी। तां देवदेवमहिषीं श्रियमाश्रयामः। यस्याः कटाक्षमृदुवीक्षणदीक्षणेन सद्यः समुल्लसितपल्लवमुल्ललास। विश्वं विपर्यय समुत्थविपर्ययं प्राक् तां देवदेवमहिषीं श्रियमाश्रयामः। यस्याः कटाक्षवीक्षाक्षणलक्षं लक्षिता महेशा स्युः। श्रीरङ्गराजमहिषी सा मामपि वीक्षतां लक्ष्मीः। इति श्रीस्तवः समाप्तः।